श्री वाराही अष्टोत्तर शतनामावळि। ऐं ग्लौं नमो वराहवदनायै नमः। ऐं ग्लौं नमो वाराह्यै नमः। ऐं ग्लौं वररूपिण्यै नमः। ऐं ग्लौं क्रोडाननायै नमः। ऐं ग्लौं कोलमुख्यै नमः। ऐं ग्लौं जगदम्बायै नमः। ऐं ग्लौं तरुण्यै नमः। ऐं ग्लौं विश्वेश्वर्यै नमः। ऐं ग्लौं सङ्खिन्यै नमः। ऐं ग्लौं चक्रिण्यै नमः। ऐं ग्लौं खड्गशूलगदाहस्तायै नमः। ऐं ग्लौं मुसलधारिण्यै नमः। ऐं ग्लौं हरसगादिसमायुक्तायै नमः। ऐं ग्लौं भक्तानामभयप्रदायै नमः। ऐं ग्लौं इष्टार्थदायिन्यै नमः। ऐं ग्लौं घोरायै नमः। ऐं ग्लौं महाघोरायै नमः। ऐं ग्लौं महामायायै नमः। ऐं ग्लौं वार्ताल्यै नमः। ऐं ग्लौं जगदीश्वर्यै नमः। ऐं ग्लौं अण्डे अण्डिन्यै नमः। ऐं ग्लौं रुण्डे रुण्डिन्यै नमः। ऐं ग्लौं जम्भे जम्भिन्यै नमः। ऐं ग्लौं मोहे मोहिन्यै नमः। ऐं ग्लौं स्तम्भे स्तम्भिन्यै नमः। ऐं ग्लौं देवेश्यै नमः। ऐं ग्लौं शत्रुनाशिन्यै नमः। ऐं ग्लौं अष्टभुजायै नमः। ऐं ग्लौं चतुर्हस्तायै नमः। ऐं ग्लौं उन्नतभैरवाङ्गस्थायै नमः। ऐं ग्लौं कपिलालोचनायै नमः। ऐं ग्लौं पञ्चम्यै नमः। ऐं ग्लौं लोकेश्यै नमः। ऐं ग्लौं नीलमणिप्रभायै नमः। ऐं ग्लौं अञ्जनाद्रिप्रतीकासायै नमः। ऐं ग्लौं सिंहारुद्रायै नमः। ऐं ग्लौं त्रिलोचनायै नमः। ऐं ग्लौं श्यामलायै नमः। ऐं ग्लौं परमायै नमः। ऐं ग्लौं ईशान्यै नमः। ऐं ग्लौं नील्यै नमः। ऐं ग्लौं इन्दीवरसन्निभायै नमः। ऐं ग्लौं कणस्थानसमोपेतायै नमः। ऐं ग्लौं कपिलायै नमः। ऐं ग्लौं कलात्मिकायै नमः। ऐं ग्लौं अम्बिकायै नमः। ऐं ग्लौं जगद्धारिण्यै नमः। ऐं ग्लौं भक्तोपद्रवनाशिन्यै नमः। ऐं ग्लौं सगुणायै नमः। ऐं ग्लौं निष्कलायै नमः। ऐं ग्लौं विद्यायै नमः। ऐं ग्लौं नित्यायै नमः। ऐं ग्लौं विश्ववसङ्कर्यै नमः। ऐं ग्लौं महारूपायै नमः। ऐं ग्लौं महेश्वर्यै नमः। ऐं ग्लौं महेन्द्रितायै नमः। ऐं ग्लौं विश्वव्यापिन्यै नमः। ऐं ग्लौं देव्यै नमः। ऐं ग्लौं पशूनामभयकारिण्यै नमः। ऐं ग्लौं कालिकायै नमः। ऐं ग्लौं भयदायै नमः। ऐं ग्लौं बलिमांसमहाप्रियायै नमः। ऐं ग्लौं जयभैरव्यै नमः। ऐं ग्लौं कृष्णाङ्गायै नमः। ऐं ग्लौं परमेश्वरवल्लभायै नमः। ऐं ग्लौं नुदायै नमः। ऐं ग्लौं स्तुत्यै नमः। ऐं ग्लौं सुरेशान्यै नमः। ऐं ग्लौं ब्रह्मादिवरदायै नमः। ऐं ग्लौं स्वरूपिण्यै नमः। ऐं ग्लौं सुरानामभयप्रदायै नमः। ऐं ग्लौं वराहदेहसम्भूतायै नमः। ऐं ग्लौं श्रोणिवारालसे नमः। ऐं ग्लौं क्रोधिन्यै नमः। ऐं ग्लौं नीलास्यायै नमः। ऐं ग्लौं शुभदायै नमः। ऐं ग्लौं शुभवारिण्यै नमः। ऐं ग्लौं शत्रूणां वाक्स्तम्भनकारिण्यै नमः। ऐं ग्लौं कटिस्तम्भनकारिण्यै नमः। ऐं ग्लौं मतिस्तम्भनकारिण्यै नमः। ऐं ग्लौं साक्षीस्तम्भनकारिण्यै नमः। ऐं ग्लौं मूकस्तम्भिन्यै नमः। ऐं ग्लौं जिह्वास्तम्भिन्यै नमः। ऐं ग्लौं दुष्टानां निग्रहकारिण्यै नमः। ऐं ग्लौं शिष्टानुग्रहकारिण्यै नमः। ऐं ग्लौं सर्वशत्रुक्षयकरायै नमः। ऐं ग्लौं शत्रुसाधनकारिण्यै नमः। ऐं ग्लौं शत्रुविद्वेषणकारिण्यै नमः। ऐं ग्लौं भैरवीप्रियायै नमः। ऐं ग्लौं मन्त्रात्मिकायै नमः। ऐं ग्लौं यन्त्ररूपायै नमः। ऐं ग्लौं तन्त्ररूपिण्यै नमः। ऐं ग्लौं पीठात्मिकायै नमः। ऐं ग्लौं देवदेव्यै नमः। ऐं ग्लौं श्रेयस्कारिण्यै नमः। ऐं ग्लौं चिन्तितार्थप्रदायिन्यै नमः। ऐं ग्लौं भक्तालक्ष्मीविनाशिन्यै नमः। ऐं ग्लौं सम्पत्प्रदायै नमः। ऐं ग्लौं सौख्यकारिण्यै नमः। ऐं ग्लौं बाहुवाराह्यै नमः। ऐं ग्लौं स्वप्नवाराह्यै नमः। ऐं ग्लौं भगवत्यै नमो नमः। ऐं ग्लौं ईश्वर्यै नमः। ऐं ग्लौं सर्वाराध्यायै नमः। ऐं ग्लौं सर्वमयायै नमः। ऐं ग्लौं सर्वलोकात्मिकायै नमः। ऐं ग्लौं महिषनाशिनायै नमः। ऐं ग्लौं बृहद्वार्याह्यै नमः। इति श्री वाराही देवी अष्टोत्तरशतनामावली सम्पूर्णम्।